नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं वेदांगस्य त्रयोदशभागस्य निरूक्तस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। निरुक्तकारः यास्कस्य कालः कः विक्रमपूर्व सप्तमशतकीय अथवा विक्रमपूर्व सप्तमशताब्दी। निरुक्तस्य सुप्रसिद्धः भाष्यकारः कः आसीत्? दुर्गाचार्यः। निरुक्त भाष्यकारेषु कः अत्यन्तं प्राचीन भाष्यकारः भवति? स्कंदस्वामी। निरुक्तस्य कस्य टीका उपलभ्यते? महेश्वरस्य। सर्वमाहत्य निरुक्ते कति अध्यायाः सन्ति? 14। निरुक्तस्य कौ द्वौ अध्यायौ अप्रामाणिकौ भवतः? 13 14 निघण्टुकारः कः? यास्कः। निरुक्तस्य कति अध्यायाः प्रामाणिकाः भवन्ति? प्रथम अध्यायात् आरभ्य 12 अध्यायान् यावत् 12 अध्यायाः प्रामाणिकाः भवन्ति। निरुक्तस्य के अध्यायाः निघण्टुत्वेन उच्यन्ते? प्रथम द्वितीय तृतीयोऽध्यायाः। निरुक्ते नैगमाध्यायाः के भवन्ति? 4th 5th 6th निरुक्ते दैवताध्याये के भवन्ति? इत्युक्ते निरुक्ते दैवताध्यायाः के भवन्ति? 7th 8th 9th 10th 11th 12 निरुक्ते परिशिष्टाः के भवन्ति? नाम निरुक्ते परिशिष्टाः अध्यायाः के भवन्ति? 7th 8th 9th 10th 11th 12 निरुक्तस्य पृथक् आवश्यकता का भवति? मंत्र घटक पदार्थ ज्ञानाय। निरुक्तं नाम किं? वैदिक शब्दानां निर्वचनोद्देश्यः। आख्यानं नाम किं? प्ररोचक कथानकम्। निर्वचनं कस्य नामान्तरं भवति? निरुक्तस्य। निरुक्तस्य नाम किं? निर्वचनम्। निरुक्तस्य कर्ता कः? यास्कः। दुर्गाचार्यः कस्य शास्त्रस्य भाष्यकारः आसीत्? निरुक्त इत्याख्यशास्त्रस्य। नैगमकाण्डः कस्य भवति? निरुक्तस्य। दैवतकाण्डः कस्य ग्रन्थस्य भवति? निरुक्तग्रन्थस्य।
निघण्टुः कस्य ग्रन्थस्य अंशः अस्ति निरुक्तस्य वेदपुरुषस्य श्रोत्रं किं भवति निरुक्तं तस्मात् उच्यते निरुक्तं श्रोत्रमुच्यते। विभिन्न देवतानां उल्लेखः निरुक्ते कस्मिन् काण्डे कृतः दैवतकाण्डे निरुक्ते दैवतकाण्डस्य अन्यनाम किं परिशिष्टकाण्डः। अद्य एतावत् पर्यन्तं त्रयोदशभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः चतुर्दशभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।